श्री प्रार्थना विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगसुद्धिताय नागाननाय श्रुतियज्ञविदूषाय गौरीसुताय गणनाथ गौरीसुताय गणनाथ नमो नमस्ते नमो नमस्ते भक्तार्तिनाशनपुराय गणेश्वराय सर्वेश्वराय शुभदाय सुरेश्वराय विद्याधाराय विकटाय च वामनाय भक्तप्रसन्नवरदाय नमो नमस्ते भक्तप्रसन्नवरदाय नमो नमस्ते नमो नमस्ते नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमः नमस्ते रुद्ररूपाय करिरूपाय ते नमः विश्वरूपस्वरूपाय नमस्ते ब्रह्मचारिणे भक्तप्रियायस्तुभ्यं विनायक लम्बोदरो नमस्तुभ्यम् सततम् मोदकप्रिय निर्विघ्नम् कुरु मे देव सर्वकारेषु सर्वदा निर्विघ्नम् कुरु मे देव सर्वकार्येषु सर्वदा त्वाम् विघ्नशत्रुदलनेति च सुन्दरेति भक्तप्रियेति सुखदेति फलप्रदेति विद्याप्रदेत्यगरेति च ये स्तुवन्ति तेभ्यो गणेशवरदो भवनित्यमे